ॐ नमः शिवाय। ॐ नमः शिवाय। ॐ चित्सभानायकं वन्दे चिन्ताधिकफलप्रदम् अपर्णास्वर्णकुम्भाभकुचाश्लिष्टकळेबरम् विराट्हृदयपद्मस्थ त्रिकोणे शिवया सह स यो मे कुरुते लास्यम् अष्टलक्ष्मीः प्रयच्छतु श्रुतिस्तम्भान्तरे चक्रयुगे गिरिजया सह स यो मे कुरुते लास्यम् अष्टलक्ष्मीः प्रयच्छतु शिवकामी कुचाम्भोज सव्यभागपरिष्कृतः स यो मे कुरुते लास्यम् अष्टलक्ष्मीः प्रयच्छतु करस्थडमरुद्ध्वान परिष्कृतरवागमः स यो मे कुरुते लास्यम् अष्टलक्ष्मीः प्रयच्छतु नारदब्रह्म गोविन्द वीणातालमृदङ्गकैः स यो मे कुरुते लास्यम् अष्टलक्ष्मीः प्रयच्छतु जैमिनिं व्याघ्रपाच्छेष स्तुतिस्मेरमुखम्बुजः स यो मे कुरुते लास्यम् अष्टलक्ष्मीः प्रयच्छतु तिल्वविप्रैस्त्रयीमार्गपूजिताङ्घ्रिसरोरुहः स यो मे कुरुते लास्यम् अष्टलक्ष्मीः प्रयच्छतु मन्त्रनूपुरपद्पद्मझणज्झणितदिङ्मुखः स यो मे कुरुते लास्यम् अष्टलक्ष्मीः प्रयच्छतु अष्टलक्ष्मीप्रदातारम् शिष्टपालनतत्परम् इष्टार्थदायिनम् वन्दे ह्यष्टमूर्तिस्वरूपिणम् ॐ शुक्लाम्बरधरम् विष्णुम् शशिवर्णम् चतुर्भुजम् प्रसन्नवदनम् ध्यायेत् सर्वविघ्नोपशान्तये गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परम् ब्रह्म तस्मै श्रीगुरवे नमः यस्मात् सर्वम् समुत्पन्नम् चराचरमिदम् जगत् इदम् नमो नटेशाय तस्मै कारुण्यमूर्तये ॐ कैलासशिखरे रम्ये रत्नसिंहासने स्थितम् शङ्करम् करुणामूर्तिम् प्रणम्य परजामुदा विनयावनता भूत्वा पप्रच्छ परमेश्वरी भगवन् भव सर्वज्ञ भवतापहराव्यया त्वत्तः श्रुतम् महादेव सर्वम् नाम सहस्रकम् नटेशस्य तु नामानि न श्रुतानि मया प्रभो असकृत्प्रार्थितोऽपि तन्न तत्कथितवानसि इदानीम् कृपया शम्भो वदवाञ्छाभिपूर्तये श्रीशिवः साधु साधु महादेवी पृष्ठम् सर्वजगद्धितम् पुरा नारायणः श्रीमान् लोकरक्षापरायणः क्षीराब्धौ सुचिरम् कालम् साम्बमूर्तिधरम् शिवम् मामेकाग्रेण चित्तेन ध्यायन्यवसदच्युतः तपसा तस्य सन्तुष्टः प्रसन्नोऽहम् कृपावशात् ध्यानात् समुत्थितो विष्णुर्लक्ष्म्या माम् पर्यपूजयति तुष्टावविविधैः स्तोत्रैर्वेदवेदान्तसंहितैः वरम् वरजहे वत्स यदिष्टम् मनसि स्थितम् तत्ते दास्यामि न चिरादित्युक्तः कमलेक्षणः प्राह माम् परया भक्त्या वरम् दास्यसि चेत्प्रभो रक्षार्थम् सर्वजगतामसुराणाम् क्षयाय च सार्वात्मयोगसिद्ध्यर्थम् मन्त्रमेकम् ममादिश इति सम्प्रार्थितस्तेन माधवेनाहमम्बिके सञ्चिन्त्यानुत्तमम् स्तोत्रम् सर्वेषाम् सर्वसिद्धिदम्
नटेशनाम साहस्रमुक्तवानस्मि विष्णवे तेन जित्वा सुरान् सर्वान् रक्ष सकलम् जगति सार्वात्म्ययोगसिद्धिम् च प्राप्तवानम्बुजेक्षणः तदेव प्रार्थयस्यद्य नाम साहस्रमम्बिके पठनान्मननाद्यस्य नृत्यम् दर्शयति प्रभुः सर्वपापहरम् पुण्यम् सर्वरक्षाकरम् नृणाम् सर्वैश्वर्यप्रदम् सर्वसिद्धिदम् मुक्तिदम् परम् वक्ष्यामि शृणु हे देवी नाम साहस्रमुत्तमम् ॐ अस्य श्रीनटेशसाहस्रनाम महामालामन्त्रस्य सदाशिवऋषिः महाविराट्छन्दः श्रीमन्नटेश्वरो देवता ॐ श्रीशिवाय नमः इति बीजम् ॐ अनन्तशक्तये नमः इति शक्तिः ॐ श्रीमहेश्वराय नमः इति कीलकम् श्रीनटेश्वरप्रसादसिद्ध्यर्थे जपे विनियोगः ॐ नम्याय नमः अङ्गुष्ठाभ्याम् नमः ॐ स्वाहा नमः तर्जनीभ्याम् स्वाहा ॐ वषट्काराय नमः मध्यमाभ्याम् वषटे ॐ हुङ्काराय नमः अनामिकाभ्याम् हुम् ॐ वौषट्काराय नमः कनिष्ठिकाभ्याम् वौषटे ॐ फट्कराय नमः करतलकरपृष्ठाभ्याम् फटे ॐ नम्याय नमः हृदयाय नमः ॐ स्वाहा नमः शिरसे स्वाहा ॐ वषट्काराय नमः शिखायै वषटे ॐ हुङ्काराय नमः कवचाय हुम् ॐ वौषट्काराय नमः नेत्रत्रयाय वौषटे ॐ फट्कराय नमः अस्त्राय फटे ॐ भूर्भुवस्सुवरोम् इति दिग्बन्धः ध्यानम् ध्यायेत्कोटिरविप्रभम् तृणयनम् शीतांशुगङ्गाधरम् दक्षाङ्घ्रिस्थितवामकुञ्चितपदम् शार्दूलचर्माम्बरम् वह्निम् डोलकराभजम् डमरुकम् वामे शिवाम् श्यामलाम् कल्हाराम् जपस्रक्षुकाम् कटिकराम् देवीम् सभेशम् भजे ऊर्ण्याससुडोलवह्निसुखभृद्वामम् कराम्भोरुहम् ढक्काच्छाक्षस्रकुत्वलाभयकरम् वामम् पदम् कुञ्चितम् उद्धृत्याधरभूतपृष्ठविलसत् दक्षाङ्घ्रिमर्धाम्बिकम् सामीवस्त्रसुवेणिदृक्कुचभरम् ध्यायेन्नटम् मेळनम् ध्यायेदात्मविमोहसंस्थितपदम् रक्तांशुकम् शङ्करम् किञ्चित् कुञ्चितवामपादमतुलम् व्यालम् बबाहुम् त्रिभिः वामे पौण्ड्रधनुश्च पाशदहनो दक्षे करैश्चाभजम् पौष्पम् मार्गणमङ्कुशम् डमरुकम् बिभ्राणमच्छच्छविम् लम् पृथिव्यात्मने गन्धम् कल्पयामि हम्माकाशात्मने पुष्पम् कल्पयामि यम् वायुवात्मने धूपम् कल्पयामि रम्बह्नात्मने दीपम् कल्पयामि वम् अमृतात्मने अमृतम् कल्पयामि संसर्वात्मने सर्वोपचाराणि कल्पयामि ॐ श्रीशिव श्रीशिवानाथ श्रीमान् श्रीपतिपूजितः शिवङ्करः शिवतरः शिष्टहृष्टः शिवादमः अखण्डानन्दचिद्रूपः परमानन्दताण्डवः अपस्मृतिन्यस्तपादः कृत्तिवासाः कृपाकरः कालीवादः प्रियः कालः कालातीतः कलाधरः कालनेता कालहन्ता कालचक्रप्रवर्तकः कालज्ञः कामदः कान्तः कामारिः कामपालकः कल्याणमूर्तिः कल्याणी रमणः कमलेक्षणः कालकण्ठः कालकालः कालकूटविशासनः कृतज्ञः कृतिसारज्ञः कृशानः कृष्णपिङ्गलः करिचर्माम्बरधरः कपालीकलुषापहः कपालमालाभरणः कङ्कालः कलिनाशनः कैलासवासी कामेशः कविः कपटवर्जितः कमनीयः कलानाथशेखरः कम्बुकन्धरः कन्दर्पकोटिसदृशः कपर्दी कमलाननः कराद्यधृतकालाग्निः कदम्बकुसुमारुणः कमनीयनिजानन्दमुद्राञ्चितकराम्बुजः स्फुरड्डमरुनिध्याननिर्जिताम्बोधिनिस्वनः उद्दण्डताण्डवश्चण्ड ऊर्ध्वताण्डवपण्डितः सव्यताण्डवसम्पन्नो महाताण्डववैभवः
ब्रह्माण्डकाण्डविस्फोटमहाप्रलयताण्डवः महोग्रताण्डवाभिज्ञः परिभ्रमणताण्डवः नन्दिनाट्यप्रियो नन्दीनटेशो नटवेषभृत् कालिकानाट्यरसिको निशानटननिश्चलः भृङ्गिनाट्यप्रमाणज्ञो भ्रमरायितनाट्यकृते वियदादिजगत्स्रष्टा विविधानन्ददायकः विकाररहितो विष्णुर्विराडीशो विराण्मयः विराड्हृदयपद्मस्थो विधिर्विश्वाधिको विभुः वीरभद्रो विशालाक्षो विष्णुबाणो विशाम्पतिः विद्यानिधिर्विरूपाक्षो विश्वयोनिर्वृषध्वजः विरूपो विश्वदिग्व्यापी वीतशोको विरोचनः व्योमकेशो व्योममूर्तिर्व्योमाकारो व्यजाकृतिः व्याघ्रपादप्रिजो व्याघ्रचर्मधृद्व्याधिनाशनः व्याकृतो व्यापृतो व्यापी व्याप्यसाक्षी विशारदः व्यामोहनाशनो व्यासो व्याख्यामुद्रालसत्करः वरदो वामनो वन्द्यो वरिष्ठो वज्रवर्मभृत् वेदवेद्यो वेदरूपो वेदवेदान्तवित्तमः वेदार्थविद्वेदजो निर्वेदाङ्गो वेदसंस्तुतः वैकुण्ठवल्लभो वर्ष्यो वैश्वानरविलोचनः समस्तभुवनं व्यापी समृद्धिः सततोदितः सूक्ष्मात् सूक्ष्मतरः सूर्यः सूक्ष्मस्थूलत्ववर्जितः जह्नुकन्याधरो जन्मजरा मृत्युनिवारकः शूरसेनः शुभाकारः शुभ्रमूर्तिः अनर्घरत्नखचितकिरीटो निकटे स्थितः सुधारूपः सुराध्यक्षः सुभ्रूः सुखगणः सुधीः भद्रो भद्रप्रदो भद्रवाहनो भक्तवत्सलः धगणेत्तहरो भर्गो भवद्घ्नो भक्तिमन्निधिः अरुणः शरणः शर्वः शरण्यः शर्मदः शिवः पवित्रः परमोदारः परमापन्निवारकः सनातनः समः सत्यः सत्यवादी समृद्धितः धन्वी धनाधिपो धन्यो धर्मगोप्ताधराधिपः तरुणस्तारकस्ताम्रस्तरिष्णस्तत्त्वबोधकः राजराजेश्वरो रम्यो रात्रिञ्चरविनाशनः गह्वरेष्ठो गणाधीशो गणेशो गतिवर्जितः पतञ्जलिप्राणनाथः परापरविवर्जितः परमात्मा परञ्ज्योतिः परमेष्ठी परात्परः नारसिंहो नगराध्यक्षो नादान्तो नादवर्जितः नमदानन्ददो नम्यो नगराजनिकेतनः दैव्योऽभिषक्प्रमाणज्ञो ब्रह्मण्यो ब्राह्मणात्मकः कृताकृतः कृशः कृष्णः शान्तिदशरभाकृतिः ब्रह्मविद्याप्रदो ब्रह्म बृहद्गर्भो बृहस्पतिः सद्यो जातः सदाराध्यः सामगः सामसंस्तुतः अघोरोद्भुतचारित्र आनन्दवपुरगणीः सर्वविद्यानामीशान ईश्वरानामधीश्वरः सर्वार्थः सर्वधातुष्टः सर्वशास्त्रार्थसम्मतः सर्वज्ञः सर्वदस्थाणुः सर्वेशः समरप्रियः जनार्दनो जगत्स्वामी जन्मकर्मनिवारकः मोचको मोहविच्छेत्ता मोदनीयो महाप्रभुः युक्तकेशो विविशदो विश्वक्सेनो विशोधकः सहस्राक्षः सहस्राङ्घ्रिः सहस्रवदनाम्बुजः सहस्राक्षार्चितः सम्राट् सम्भ्राता सम्पदालयः बभ्रुर्बहुविधाकारो बलप्रमथनो बली मनोभर्ता मनोगम्यो मननैकपरायणः उदासीन उपद्रष्टा मौनगम्यो मुनीश्वरः अमानी मदनो मन्युरमानो मानदो मनुः यशस्वी यजमानात्मा यज्ञभुग्यजनप्रियः मेढुष्टमो मृगधरो मृकण्डुतनयप्रियः पुरुहूतः पुरद्देशी पुरत्रजविहारवान् पुण्यः पुमान् पुरुषयः पूषा पूर्णः पुरातनः शयानश्चन्तमश्चान्तश्चासकश्चामलाप्रियः भावज्ञो बन्धविच्छेत्ता भावातीतो भयङ्करः मनीषी मनुजाधीशो मिथ्या प्रत्ययनाशनः निरञ्जनो नित्यशुद्धो नित्यबुद्धो निराश्रयः निर्विकल्पो निरालम्बो निर्विकारो निरामयः निरङ्कुशो निराधारो निरपायो निरत्यजः गुहाशयो गुणातीतो गुरुमूर्तिर्गुहप्रियः प्रमाणः प्रणवः प्राज्ञः प्राणदः प्राणनायकः सूत्रात्मा सुलभस्वच्छः सूदरः सुन्दराननः कपालमालालङ्कारः कालान्तकवपुर्धरः दुराराध्यो दुराधर्षो दुष्टदूरो दुरासदः दुर्विज्ञेयो दुराचारनाशनो दुर्मदान्तकः सर्वेश्वरः सर्वसाक्षी सर्वात्मा साक्षिवर्जितः सर्वद्वन्द्वक्षयकरः सर्वापद्दिनिवारकः
सर्वप्रियतमः सर्वदारिद्र्यक्लेशनाशनः द्रष्टादर्शयितादान्तो दक्षिणामूर्तिरूपभृति दक्षाध्वरहरो दक्षो दहरस्थो दजानिधिः समदृष्टिः सत्यकामः सनकादिमुनिस्तुतः पतिः पञ्चत्वनिर्मुक्तः पञ्चकृत्यपरायणः पञ्चयज्ञप्रियः पञ्चप्राणाधिपतिरव्ययः पञ्चभूतप्रभुः पञ्चपूजासन्तुष्टमानसः विघ्नेश्वरो विघ्नान्ता शक्तिपाणीश्वरोद्भवः गूढो गुह्यतमो गोप्यो गोरक्षिगणसेवितः सुव्रतः सत्यसङ्कल्पस्वसंवेद्यः सुखावहः योगगम्यो योगनिष्ठो योगानन्दो युधिष्ठिरः तत्त्वावबोधस्तत्त्वेषस्तत्त्वभावस्तपोनिधिः अक्षरस्त्रक्षरस्त्रक्षः पक्षपातविवर्जितः माणिभद्रार्चितो मान्यो मायावी मान्त्रिको महान् कुठारभृत्कुलाद्वीषः कुञ्चितैकपदाम्बुजः यक्षराज्ञफलदो यज्ञमूर्तिर्यशस्करः सिद्धेशः सिद्धजनकः सिद्धान्तः सिद्धवैभवः रविमण्डलमध्यस्थो रजो गुणविवर्जितः वह्निमण्डलमध्यस्थो वर्षीयान् वरुणेश्वरः सोममण्डलमध्यस्थः सोमः सौम्यः सुहृद्वरः दक्षिणाग्निर्गार्हपत्यो दमनो दानवान्तकः चतुर्वक्त्रश्चक्रधरः पञ्चवक्त्रः परन्तपः विश्वस्यायतनो वर्यो वन्दारुजनवत्सलः गायत्रीवल्लभो गार्ग्यो गायकानुगृहोन्मुखः अनन्तरूप एकात्मा स्वस्तरुर्व्याहृतिस्वधा स्वाहारूपो वसुमना वटुकः क्षेत्रपालकः श्राव्यः शत्रुहरः शूली श्रुतिस्मृतिविधायकः अप्रमेयो प्रतिरथः प्रद्युम्नः प्रमथेश्वरः अनुत्तमोऽनुदासीनो मुक्तिदो मुदिताननः ऊर्ध्वरेता ऊर्ध्वपादः प्रौढनर्तनलम्पटः महामायो महाग्रासो महावीर्यो महाभुजः महानन्दो महास्कन्धो महेन्द्रो महसान्निधिः भ्राजिष्णुर्भावनागम्यो भ्रान्तिज्ञानविनाशनः महर्धिर्महिमाधारो महासेन गुरुर्महा सर्वभृत्सर्गः सर्वहृत्कोशसंस्थितः दीर्घपिङ्गजटाजोटो दीर्घबाहुर्दिगम्बरः सम्यद्वामः संयमेन्द्रः संशयच्छित्सहस्रदृक् हेतुदृष्टान्तनिर्मुक्तो हेतुर्हेरम्बजन्मभूः हेलाविनिर्मितजगद्धेमश्वश्वो हिरण्मजः सकृद्विभातः संवेत्ता सदसत्कोटिवर्जितः स्वात्मस्थस्वायुधस्वामी स्वानन्यस्वांशिताखिलः रातिर्दातिश्चतुष्पादस्वात्मबन्धहरस्वभूः वशीवरेण्यो विततो वज्रभृद्वरुणात्मकः चैदन्यञ्चिच्छिदद्वैतश्चिन्मात्रश्चित्सभाधिपः भूमा भूतपतिर्भाव्यो भूर्भुवो व्याहृतिः प्रियः वाच्यवाचकनिर्मुक्तो वागीशो वागगोचरः वेदान्तकृत्तुरिजपादो वैद्युतः सुकृतोद्भवः अशुभक्षयगृज्योतिरनाकाशो विलेपकः आप्तकामो नुमन्तात्मा कामो भिन्नो ननुर्हरः अस्नेहः सङ्गनिर्मुक्तो ह्रस्वो दीर्घो विशेषकः स्वच्छन्दस्वच्छसंवित्तिरन्वेष्टव्यो श्रुतो मृतः अपरोक्षो वृणोलिङ्गो विद्वेष्टा प्रेमसागरः ज्ञानलिङ्गो गतिर्ज्ञानी ज्ञानगम्यावभासकः शुद्धस्फटिकसङ्काशः कृतिप्रस्तुतवैभवः हिरण्यबाहुः सेनानी हरिकेशो दिशाम्पतिः सस्मिञ्जरः पशुपतिस्तुषीमानद्धना